नमो देव्ये महादेव शिवाय सतं नमः नमः प्रकृताय भद्राय नियतं प्रणताय अस्मं ताम्र रुद्राय नमो नियतं गौरीधात्रे नमो नमः ज्योतिर्वसाय चतुर्भुजाय सुखाय सतं नमः कल्याणं प्रणताय वृद्धिं सिद्धे कृमो नमो नमः नेत्रवातं भूवृताय लक्ष्मणाय सर्वनाथाय ते नमो नमः दुर्गाय दुर्गपुराय सराय सर्वकारणे ख्यातं ततः कृष्णाय धर्मत आयं सतं नमः अतिसुरदास नताशे नमो नमः नमो जगत पृष्ठे देवी कृते नमो नमः या देवी सर्वोत्तु विष्णु विस्ताय समृताय नमस्तस्यै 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 नमो नमः या देवी सर्वोत्तु चतुर्णामस्ते नमस्ते सस्यै नमस्तस्यै नमस्तस्यै नमो नमः या देवी सर्वोत्तु बुद्धिरूपण संस्थाय नमस्तस्यै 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 नमो नमः या देवी सर्वोत्तु इंद्राणम संस्थाय नमस्तस्यै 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 नमो नमः या देवी सर्वोत्तु क्षुधारूपण संस्थाय नमस्तस्यै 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 नमो नमः या देवी सर्वोत्तु छायारूपण संस्थाय नमस्तस्यै नमस्तस्यै नमो नमः या देवी सर्वोत्तु शक्तिरूपण संस्थाय नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपणां संस्थाय नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपसंस्थाय नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपसंस्थाय नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपण संस्थाय नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपण संस्थाय नमस्तस्यै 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 नमो नमः या देवी सर्वोत्तु सद्दारूपण संस्थाय नमस्तस्यै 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 नमो नमः या देवी सर्वोत्तु कांतिरूपण संस्थाय नमस्तस्यै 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 नमो नमः या देवी सर्वोत्तु लक्ष्मी रूपण संस्थाय नमस्तस्यै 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 नमो नमः या देवी सर्वोत्तु सुवृत्तिरूपणां संस्थाय नमस्तस्यै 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 नमो नमः या देवी सर्वोत्तु रूपणां संस्थाय नमस्तस्यै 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 नमो नमः या देवी सर्वोत्तु दयारूपण संस्थाय नमस्तस्यै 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 नमो नमः या देवी सर्वोत्तु तृष्णरूपण संस्थाय नमस्तस्यै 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 नमो नमः या देवी सर्वोत्तु मातृरूपण संस्थाय नमस्तस्यै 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 नमो नमः या देवी सर्वोत्तु भ्रान्तिरूपणानां संस्थाय नमस्तस्यै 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 नमो नमः इन्द्रामा आयधीराष्ट्रिं भूतानिं चाक्लिशं यावतेषु तस्य व्याप्तिदे नमो नमः चितिरूपणायं याय कृष्वाद्यव्यायं स्तं जगत्ते नमस्तस्यै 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 नमो नमः सुतासुरं पूर्वाभिष्टासनायं तथा सुरेशनन्दिनेषु सुवेताय क्रोति सन सुवे हेतुश्रुरी शुभानिं मन्द्राळवायन्तीं चापदं या साप्रदं चौदा दैत्यात्पित्रं रश्माभिधीर ईशे च श्रेष्ठ नरमयस्ते या च स्मृतं त्वाक्षमेव हन्ति न सर्वदा भक्ति